राजधानी दिल्ली के पास बसे नोएडा के ग्राम सुनपुरा में सन 2016 से संचालित संस्था नाम अभयदानम एक ऐसी संस्था है जो मूक प्राणियों एवं असहाय पशु पक्षियों की मदद के लिए सदैव तत्पर रहती है। अस्पताल में उपस्थित डॉक्टर एवं अन्य सदस्य 24 घंटे दिल्ली एनसीआर से पशु पक्षियों को रेस्क्यू एवं उनका उचित इलाज का जीवन दान देने का नेक कार्य कर रहे हैं। साथ ही यहाँ पर स्थित ज्ञान दानम गुरुकुल में नौनिहालों को लौकिक शिक्षा के साथ नैतिक शिक्षा एवं जैन शिक्षा भी दी जाती है। इसके साथ ही संस्था द्वारा स्थापित औषधानम आयुर्वेदिक एवं प्राकृतिक चिकित्सा केंद्र में लोगों का निशुल्क उपचार भी किया जा रहा है। साथ ही यहाँ पर संचालित है हथकरघा एवं हस्तशिल्प प्रशिक्षण केंद्र, जिसमें युवाओं को विभिन्न कलाओं का निशुल्क प्रशिक्षण प्रदान किया जाता है। सन 2017 में यहाँ श्री दिगंबर जैन मंदिर की स्थापना की गई, जिसमें श्री 1008 शांतिनाथ भगवान की जिन प्रतिमा को स्थापित किया गया। लगभग 500 वर्ष प्राचीन प्रतिमा सिद्ध क्षेत्र अरिहंतगिरी तमिलनाडु से यहाँ लाई गई है। प्रभु की छवि इतनी निराली है कि हर कोई श्रद्धालु उन पर मोहित हो जाता है। ये नोएडा का एकमात्र ऐसा जिनालय है जहाँ प्रतिदिन आर्ष परंपरा के अनुसार प्रभु की शांति धारा अभिषेक किया जाता है। वर्तमान में पशुजन्य दुग्ध पदार्थ क्रूरता मुक्त न होने के कारण अभिषेक हेतु उसके वनस्पति जन्य विकल्पों जैसे कि नारियल दूध, नारियल जल, पुष्प एवं फलों के रसों का प्रयोग किया जाता है। क्षेत्र पर भव्य मंदिर के साथ हस्तलिखित पांडुलिपि संग्रहालय, जैन वीगन भोजनालय, गुरुकुल इत्यादि निर्माणाधीन है। आप भी ऐसे मनमोहक स्थान पर शांति धारा कर सौभाग्य प्राप्त करें। इस कार्यक्रम के प्रेरणा स्रोत हैं चारित्र चक्रवर्ती आचार्य श्री 108 शांति सागर जी महाराज, पुण्यार्जक संस्थानम अभयदानम। ॐ ह्रीं श्रीं क्लीं ऐं अरहं वं वं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय। ॐ नमो आरते भगवते श्रीमते पवत जलेन अभिषिञ्च्यामिति करोमि स्वाहा। ॐ ह्रीं श्रीं विश्वदेवीरान्ताञ्जले स्नपामिति स्वाहा। ॐ ह्रीं श्रीमन्तं भगवन्तं कृपालसन्तं श्री विश्वादि महाविपुरं चतुर्विस्थितङ्गपुरं दिवम् अद्यनदिमद्लोके जम्बूद्वीपे वरक्षेत्रे आरखण्डे भारतदेशे गौतमबुद्धनगरे सोनपुरा ग्रामे एतत् शांतिनाथ दिगंबर जिन चेतला 2548 मासानुमासे माघ मासे कृष्ण पक्षे तिथो अष्टमी दिन मंगल से पूर्ण विलम श्री शांति भगवान सुसानिध्य मुनि आरिका सब सविगण सकल कर्म जातम चतुर्कलश अभिषेकम करोमि स्वाहा। ह्रीमिति चंदनम लेपनम करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्युवनपते सुगंधे जलाभिषेकम करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्युवनपते नारिकेलरसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्युवनपते दाडिं रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्युवनपते दाडिं रसाभिषेकं करोमि स्वाहा। ॐ नमः सिद्धेभ्यः श्री वीतरागाय नमः। ॐ नमो आरते भगवते श्रीमते पास्थितंकराय द्वादशगण परिवेष्टित शुक्ल ध्यान पवित्र सर्वज्ञ स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्यमहि व्याप्ताय अनंत संसाचक परिवर्धनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रैलोक्य वसंकराय सत्य ज्ञानाय सत्य व्यामिनी धनन फलामंडा ऋषि आर्यका श्रावक श्राविका प्रमुख चतुसंग सर्ग विनाशनाय घातिकरम विनाशनाय घातिकरम विनाशनाय अवयम छिन्न छिन्न भिन्न भिन्न मृत्युम अतिकामं रतिकामं क्रोधं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वभयं सर्वदुष्टभयं सर्वमरगभयं सर्वात्मं चक्रभयं सर्वपरमन्त्रान् सर्वसुरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वनरमारीं सर्वगजमारीं सर्वाश्वमारीं सर्वगौमारीं सर्वमहिषमारीं सर्वधनमारीं सर्ववृक्षमारीं सर्वगुलमारीं सर्वपातमारीं। सर्वपुष्पमारें सर्वफलमारें सर्वराष्ट्रमारें सर्वदेशमारें सर्वविषमारें सर्ववितासाग्निवयं सर्ववेदनीयं सर्वमोहिनीयं सर्वकर्माष्टकम्। ओम सुदर्शन महाराज मम चक्र विक्रम तेजोबल सौर वीर शांतिं कुरु कुरु सर्वजनानंदनम सर्वभ्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेट करवन मत्तन पत्तन दौड़मुख संभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजमहानंदनम सर्व दुःखम हन हन दह दह पच्य पच्य कुट्ट कुट्ट शीघ्रं शीघ्रं यत् सुखं तेषु लोकेषु व्याधि विषन्वजितम् अभ्यं क्षे महारोग्यं स्वस्तिरस्तु विधीयते सिंहस्तु कुलगोत्रधनधानं सदास्तु। चंद्र पूजमल्ली वर्धमान पुष्पदान शीतलनाथ मुनीश्वर नेमिनाथ पास्तितंकरभ्यो नमः। श्री शांतिरस्तु सिंहस्तु जयोस्तु नित्यमारुमस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अवृद्धिरस्तु कुलगोत्र धनधानं सदास्तु। श्री सद्धरम बल आयु आरोग्य ऐसा वृद्धिरस्तु। ओम ह्रीं श्रीं अरहं नमो संपूर्ण कल्याण मंगल मोक्ष पुष्याश भवतु। ओम नमो अर्हते भगवते श्रीमते प्रतीक्षणा से दुष्कलमसाय दिव्य तेज मूर्ति नमः। श्री शांतिनाथाय शांतिकराय सर्व पापनाशनाय सर्व विघ्न विनाशनाय सर्व रोगाप मृत्यु विनाशनाय सर्व परकश विनाशनाय सर्व क्षामडामर विनाशनाय। ओम ह्रां ह्रीं ह्रूं ह्रौं ह्रा अस्या नमः। सर्व देश चतुर्विध संग तथैव सर्व विषय तथैव श्रीमान संस्काजी जैन समस्त परिवार श्रीमान गौरव कुमार जी जैन रजनी जैन समस्त परिवार से श्रीमान नीरज कुमार जी जैन समस्त परिवार श्रीमती ममता जी जैन समस्त परिवार श्रीमान अभिषेक कुमार जी मोबई वाले समस्त परिवार से श्रीमान अभिषेक कुमार जी मडावड़ा वाले समस्त परिवार श्रीमान आशीष नगर आशीष जी जैन लक्ष्मी नगर निवास समस्त परिवार से संस्थानम अभयदान समस्त परिवार से संस्थानं ज्ञानदानं समच्छाच्छात्रां ज्ञानवैद्य समस्त जैन समाजस्य सर्वे शान्तिं कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु वसट् स्वाहा। शांति शिरोधित जिनेश्वर शासनानां शांति निरंतर तपो भव भावितान शांति कसाय जय जम्बित वैभवानां शांति स्वभाव महिमानिमुपागतानां सम्पूजिकानां प्रतिपालकानां एतेन सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवज्जिनेन्द्र। ॐ ह्रीं अष्टप्रातिहर मध्ये छत्रत्यं स्थापयामि। ॐ ह्रीं अष्टप्रातिहर मध्ये चमरद्वयं स्थापयामि। श्री शान्तिनाथ पंचम चक्र सरद्वादश मनन तनोपदिपाय तिनके चरण कमल के पूजे रोग सुख दुख दारिद जाय। ओम ह्रीं श्री शांतिनाथ स्वामी जिनेन्द्र अभिषेक के उपरांत श्री शांति धारा पूर्ण गमन पामते स्वाहा। आत्म शांति पाने चरणों में सविनय शीश नवाता हूँ। ओम ह्रीं श्री चक्रवर्ती आचार्य श्री शांति सागर जी मुनिंद्र अनर्घ्य पद प्राप्त अर्घम नृपामते स्वाहा। जगदी के ईस नवाते शीश आत्महित का जा अभिषेक करें जिन राजा। नंदीश्वर अनुपम जिन मंदिर जिन प्रतिमा है अतिशय सुंदर भक्ति में झूमे इंद्र बजावे बाजा अभिषेक करें जिन राजा। इस कार्यक्रम के प्रेरणा स्रोत थे चारित्र चक्रवर्ती आचार्य श्री 108 शांति सागर जी महाराज, पुण्यार्जक संस्थानम अभयदानम।